चित्रगुप्ता नमस्तुभ्यं यमराजसुसेविता जनानां पुण्यपापान्निष्पक्षपातलेखन चित्रा नक्षत्रसञ्जाता चैत्रमास प्रपूजिता विशेषेण चित्रगुप्त नमोऽस्तु ते चित्रादित्यं च सर्वज्ञं सूर्याराधनतत्परं सूर्यवंशसमुत्पन्नं चित्रगुप्तं नमाम्यहं भानुर्विभानुर्वीर्यश्च विश्वभानुप्रतीन्द्रियः चारु सुचारुश्चारुस्तः चित्रचारुश्च चित्रकः वान्मतिमानेते चित्रगुप्तस्य सेवका जन्तूनां कर्मणां सर्वे साक्षिणो गूढचारिणः चित्रगुप्तव्रताधीशं नानाजनसुसेवितं कल्पोक्तविधिना पूज्यं वाञ्छापूर्णं नमाम्यहम् रत्नसिंहासनासीनं यमलोकनिवासिनं धर्मराजप्रियं देवं वन्देहं सच्चलेखनं वारणस्यां महाभक्त्या चित्रगुप्तेन स्थापितं सर्वपापहरं वन्दे चित्रगुप्तेश्वरं सदा चित्रगुप्ताष्टकमिदं केदारकविना कृतं पठितव्यं चैत्रमासे नित्यं पापहरं शुभं पठितव्यं चैत्रमासे नित्यं पापहरं शुभं नित्यं पापहरं शुभम्